अथ श्री शनि अष्टोत्तरशतनामस्तोत्रम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। ॐ शनैश्चराय नमः। अथ शनैश्चरस्तोत्रम्। विनियोगः। श्रीगणेशाय नमः। अस्य श्रीशनैश्चरस्तोत्रस्य। दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोणोऽन्तको रौद्रयमोऽथवभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरः सुरः किं पुरुषो रगीन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान् दानैर्लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रन्ध्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। इति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। अथ महाकाल शनिमृत्युञ्जयस्तोत्रम् विनियोगः। ॐ अस्य श्री महाकाल शनिमृत्युञ्जय स्तोत्र मन्त्रस्य पिप्पलादर्शी अनुष्टुप छन्दो महाकाल शनिर्देवता संबीजं मायशक्ति कालपुरुषायिते कीलकं मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलादृशोर्भाञ्जितदिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितम्। पार्वत्युवाच भगवन् देवदेवेश भक्तानुग्रहकारक अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शने मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणाम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुष्व महेश्वरे ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहोग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्मोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्वोतुण्डुचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनौ स्यार्वः पठिन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेद्दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्षाय चास्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेद्ब्राह्मो महारौद्राय ते नमः। ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वैचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वो न्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेज्जार्मो नमः संवर्तकाय च जङ्घयोर्भावयेज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेज्जङ्घो भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत्कृष्णरुचे नमः। उरुद्वये वारुणां न्यसेत्कालभृते नमः। पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेदृस्त्रं नमः श्यामातराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्यसत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्यसद्वामहस्ते त्रिदण्डोल्लसिताय च। दक्षोर्ध्व भावयेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसुं मूर्धध्व नमो वै चापधारिणे। त्रिस्यं न्यसेदृक्षबाहो नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहो चोग्रचापायते नमः। मद्यां विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च। भावयेदृक्षनासाया मर्यमाणस्वयोगिने। भावयेद्वामनासायां हस्तक्षं धारिणे नमः। त्वांश्रं नसेदृक्षकर्णे क्रीशकान्न प्रियायते। स्वातिम्ने सद्वामकर्णे नमो ब्रह्ममयायते। विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते। विश्वम्भे भावयेक्षीर्षे सन्ध्यौ कालायते नमः। प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते। नेत्रयोः सन्धावायुस्म द्योगं भीष्मायते नमः। सौभाग्यं भावयेन्नासा सन्धो फलासनाय च। शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धो विभायते। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। घृतिम्ने सदृक्षबाहो पृष्ठे छायासुताय च। तन्मूलसन्धो शूलं च न्यसेद्रुग्रायते नमः। तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलिमूल सन्धो कृष्णायते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः। तत्कुर्परे नसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते। नसेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे। तज्जानो भावयेत्सिद्धिं महादेहायते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धो घोरायते नमः। न्यसेत्तदङ्गुलिसन्धो शुभं रौद्रायते नमः। न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः। इन्द्रे तद्गुल्फसन्धो च योगाधीशायते नमः। न्यसेदङ्गुलिसन्धो नमो भव्याय वैधृतिं। चर्मणि भवकर्णं भावयेद्रज्वने नमः। बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे। तैतिलं भावयेन्मनसे आममांसप्रियायते। गरं न्यसेद्वपायां च सर्वग्रासायते नमः। नसेद्वरिजं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावयेद्दृष्टिं नमो मुन्यग्रतेजस नमो मन्युग्रतेजस। रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्चज। मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूत सतमखे विश्ववेदो विधुंस्तथा। मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान्। मुहूर्तांश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृश्यते। वक्राय चात्रिक्रूराय नमस्ते वामदृश्यते। नमस्ते वामदृश्यये वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुध्न्यपूषा जपस्द्रष्टांश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत् ऊर्ध्वहस्तदक्षिणेखस्वत्यकालाय ते नमः। तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजीवांश्च विष्णुतिग्मदुतिन्यसेत् ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद् भीमादृशे नमः। सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च। भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालनुम्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनान्दन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डी स उच्यते। विद्युदाकलितो नद्यां समारूढो सराधिपः। चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः। क्षतजस्तामसीशोभिः स्थिरात्मा विद्युतायुतुः। नमन्तो मनुरित्येषः शनितुष्टिकरः शिवे। आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः। तस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये। ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः। दिवा सौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकम्। वेधगे वामवेधे वा जपेदर्धसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा। तत्र दासो भवेद्यावत् पठेत्तावद्ऋणावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च। गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रयं वाथ शतयुग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्थमूले तैलकुम्भाग्रतो गृहे। नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं। परं स्वत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं। कालक्रमेण कथितं न्यासक्रमसमन्वितं। प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं। नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा। न काले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं सनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं। कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमेदिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टोघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। ॐ शनैश्चराय नमः। अथ शनैश्चरस्तोत्रम् विनियोगः। श्रीगणेशाय नमः। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः, शनैश्चरो देवता, त्रिष्टुप् छन्दः, शनैश्चरप्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोणोऽन्तको रौद्रयमोऽथवभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरः सुरः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान् दानैर्लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहाद्गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी। एकस्त्रिधारिज्ञजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रन्ध्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि 10 नामानि प्रातुरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। इति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। अथ महाकाल शनिमृत्युञ्जयस्तोत्रम् विनियोगः। ॐ अस्य श्री महाकाल शनिमृत्युञ्जय स्तोत्रं मन्त्रस्य पिप्पलादर्शी अनुष्टुप छन्दो महाकाल शनिर्देवता संबीजं मायशक्ति कालपुरुषायिते कीलकं मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलादृशोर्भाञ्जितदिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितम्। पार्वत्युवाच भगवन् देव देवेश भक्तानुग्रहकारका अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शनिमृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः। अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवोऽधुना। सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतंस्त्रेषु तच्छृणुष्व महेश्वरे। ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहोग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्मोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्वोतुण्डुचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः। कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते। मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः। भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन्। श्रावणं भावयेद्दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत्। नमो वै दुर्निरीक्षाय चाश्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत्। मार्गशीर्षं न्यसेद्ब्राह्मो महारौद्राय ते नमः। ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत्। नमः कालप्रबोधाय माघं वैचोदरे न्यसेत्। मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वोन्यसे चैत्रमासं नमः शिवों भवाय च। वैशाखं विन्यसेज्जार्वो नमः संवर्तकाय च। जङ्घयोर्भावयेज्येष्ठं भैरवाय नमस्तथा। आषाढं पाद्योश्चैव शनये च नमस्तथा। कृष्णपक्षं च क्रूराय नमः आपादमस्तके। न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च। नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत्। न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च। विष्णुभं भावयेज्जङ्घो भयते शिष्टतमायते। जानुद्येये घनिष्ठां च न्यसेत् कृष्णरुचे नमः। उरुद्वये वारुणां न्यसेत् कालभृते नमः। पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च। पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा। रेवतीं च न्यसेन्नाभो नमो मन्दचराय च। गर्भदेशे न्यसेदृस्त्रं नमः श्यामातराय च। नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत्। न्यसत्कृत्तिकां हृदये नमस्तैलप्रियाय च। रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे। मृगं न्यसद्वामहस्ते त्रिदण्डोल्लसिताय च। दक्षोर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसुं मूर्धध्व नमो वै चापधारिणे। त्रिस्यं न्यसेदृक्षबाहो नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहो चोग्रचापायते नमः। मद्यां विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगर्क्षक् नमः क्रूरग्रहाय च। भावयेदृक्षनासाया मर्यमाणस्वयोगिने। भावयेद्वामनासायां हस्तक्षं धारिणे नमः। त्वांश्रं न्यसेदृक्षकर्णे कृशकान्न प्रियायते। स्वातिं न्यसद्वामकर्णे नमो ब्रह्ममयायते। विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते। विश्वम्भे भावयेक्षीर्षे सन्ध्यो कालायते नमः। प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते। नेत्रयोः सन्धा वायुस्म द्योगं भीष्मायते नमः। सौभाग्यं भावयेन्नासा सन्धो फलासनाय च। शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धो विभायते। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। घृतिं न्यसदृक्षबाहो पृष्ठे छायासुताय च। तन्मूलसन्धो शूलं च न्यसेद्रुग्रायते नमः। तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलिमूल सन्धो कृष्णायते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः। तत्कुर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यातिपातं कराग्रेषु। न्यसेत्कालकृते नमः। वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते। नसेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे तज्जानो भावयेत्सिद्धिं महादेहाय ते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धो घोराय ते नमः। न्यसेत्तदङ्गुलीसन्धो शुभं रौद्राय ते नमः। न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः। इन्द्रे तद्गुल्फसन्धो च योगाधीशाय ते नमः। न्यसेदङ्गुलीसन्धो नमो भव्याय वैधृतिं। चर्मणि भवकर्णं भावयेद्रज्वने नमः। बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे। तैतिलं भावयेन्मनसि आममांसप्रियायते। गरं न्यसेद्वपायां च सर्वग्रासाय ते नमः। नसेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावयेद्दृष्टिं नमो मुन्यग्रतेजस नमो मन्युग्रतेजस। रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्चज। मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूत सतमखे विश्ववेदो विधुंस्तथा। मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः। सत्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान्। मुहूर्तांश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृश्यते। वक्राय चात्रिक्रूराय नमस्ते वामदृश्यते नमस्ते वामदृश्यये। वामहस्तनखेष्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुध्न्यपूषां जपस्द्रष्टांश्च भावयेत्। राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे। राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत्। ऊर्ध्वहस्तदक्षिणेखस्वत्यकालाय ते नमः। तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च। समीरत्वष्टजीवांश्च विष्णुतिग्मदुतिन्यसेत्। ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे। तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद्भीमादृशे नमः। सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च। भौमवारं न्यसेत्स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका न्यसेत्केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालनुम्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनान्दन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं। मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानां भयङ्करं। मृत्युञ्जयं महाकालं। नमस्यामि शनैश्चरं कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरम्। कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरम्। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डी स उच्यते विद्युदाकलितो नद्यां समारूढो सराधिपः। चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः क्षतजस्तामसीशोभिः स्थिरात्मा विद्युतायुतुः। नमन्तो मनुरित्येषः शनितुष्टिकरः शिवे आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः त्रस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये। ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः। दिवा सौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकम्। वेधगे वामवेधे वा जपेदर्धसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा तत्र दासो भवेद्यावत् पठेत्तावद्रिनावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रयं वाथ शतयुग्मं कदाचन आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे ह्यथवा जलसन्निधौ पुण्यक्षेत्रे स्वत्वमूले तैलकुम्भाग्रतो गृहे नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना श्रोतव्यं पठितव्यं च साधकानां सुखावहं। परं स्वत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं कालक्रमेण कथितं न्यासक्रमसमन्वितं। प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं। नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा न काले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं शनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं। कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। इति। मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्। शनैश्चराय शान्ताय सर्वाभीष्टप्रदायिने शरण्याय वरेण्याय सर्वेशाय नमो नमः। सौम्याय सुरवन्द्याय सुरलोकविहारिणे सुखासेनोपविष्टाय सुन्दराय नमो नमः। घनाय घनरूपाय घनाभरणधारिणे घनसारविलेपाय खद्योताय नमो नमः। मन्दाय मन्दचेष्टाय महनीय गुणात्मने मर्त्यपावनपादाय महेशाय नमो नमः। छात्रापुत्राय सर्वाय सरतूडीरधारिणे चरस्थिरस्वभावाय चञ्चलाय नमो नमः। नीलवर्णाय नित्याय नीलाञ्जननिभाय च नीलाम्बरविभूषाय निश्चलाय नमो नमः। वेद्याय विधिरूपाय विरोधाधारभूमये भेदास्पदस्वभावाय वज्रदेहाय ते नमः। वैराग्यदाय वीराय वीतरोगभयाय च विपत्परम्परेशाय विश्ववन्द्याय ते नमः। गृन्धवाहाय गूढाय कूर्माङ्गाय कुरूपिणे कुत्सिताय गुणाढ्याय गोचराय नमो नमः। अविद्यामूलनाशाय विद्याविद्यास्वरूपिणे आयुष्कारणायाप दुद्धर्त्रे च नमो नमः। विष्णुभक्ताय विषेण विधिधाम गमे दिने विधिस्तुत्याय वन्द्याय विरूपाक्षाय ते नमः। वरिष्ठाय गरिष्ठाय वज्राङ्कुशधराय च वरदाभयहस्ताय वामनाय नमो नमः। ज्येष्ठा पत्नी समेताय श्रेष्ठाय मितभाषिणे कष्टौघनाशकर्याय पुष्टिदाय नमो नमः। स्तुत्याय स्तोत्रगम्याय भक्तिवश्याय भावने भानुपुत्राय भव्याय पावनाय नमो नमः। धनुर्मण्डलसंस्थाय धनदाय धनुष्मते तनुप्रकाशदेहाय तामसाय नमो नमः। अशेषजनवन्द्याय विशेषफलदायिने वशीकृतजनेशाय पशूनां पतये नमः। खेचराय खगेशाय घननीलाम्बराय च काष्ठिन्यमानसायार्य गणस्तुत्याय ते नमः। नीलच्छत्राय नित्याय निर्गुणाय गुणात्मने निरामयाय निन्दाय वन्दिनीयाय ते नमः। धीराय दिव्यदेहाय दीनार्तिहरणाय च दैन्यनाशकरायार्य जनगण्याय ते नमः। क्रूराय क्रूरचेष्टाय कामक्रोधकराय च कलत्रपुत्रशत्रुत्व कारणाय नमो नमः। परिपोषितभक्ताय परभीतिहराय भक्तसङ्घमनोभीष्ट फलदाय नमो नमः। इत्थं शनैश्चरायेदं नाम्नामष्टोत्तरं शतं प्रत्यहं प्रजपन्मर्त्यो दीर्घमायुरवाप्नुयात्। इति श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। ॐ शनैश्चराय नमः। अथ शनैश्चरस्तोत्रं विनियोगः। श्रीगणेशाय नमः। अस्य श्रीशनैश्चरस्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरप्रीत्यर्थं जपे विनियोगः। दशरथ उवाच। कोणोऽन्तको रौद्रयमोऽथवभ्रुः कृष्णः शनिः पिङ्गलमन्दशौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरः सुरः किं पुरुषो रगेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीडन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्यवैर्मासगुणान् दानैर्लोहेन नीलाम्बरदानतो वा पीडान्ति मन्त्रैर्निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्मस्तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात्त्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् गृहाद्गतो यो न पुनः प्रयाते तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिज्ञजुःसाममूर्ते तस्मै नमः श्रीरविनन्दनाय। सन्न्यष्टकं यः प्रयतः प्रभाते नित्यं सुपुत्रैः पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रन्ध्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संस्तुतः। एतानि दश नामानि प्रातुरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचिद् भविष्यति। इति श्रीब्रह्माण्डपुराणे श्रीशनैश्चरस्तोत्रं सम्पूर्णम्। श्रीगणेशाय नमः। अथ महाकाल शनिमृत्युञ्जयस्तोत्रं विनियोगः। ॐ अस्य श्री महाकाल शनिमृत्युञ्जय स्तोत्रं मन्त्रस्य पिप्पलादर्शी अनुष्टुप छन्दो महाकाल शनिर्देवता संबीजं मायशक्ति कालपुरुषायिते कीलकं मम अकाल मृत्युर्निवारणार्थे पाठे विनियोगः। श्री गणेशाय नमः। नीलादृशोर्भाञ्जितदिव्यमूर्तिः खड्गो त्रिदण्डे सरचापहस्तः शम्भुर्महाकालशनिः पुरारेर्जयात्यशेषासुरनाशकारे। मेरुपृष्ठे समासीनं सामरस्ये स्थितं शिवं प्रणम्य शिरसा गौरी पृच्छति स्म जगद्वितम्। पार्वत्युवाच भगवन् देव देवेश भक्तानुग्रहकारक अपमृत्युविनाशाय यत्त्वया पूर्वसूचितं तदेव त्वं महाबाहो लोकानां हितकारकं तव मूर्तिप्रभेदस्य महाकालस्य साम्प्रतं शने मृत्युञ्जयस्तोत्रं ब्रूहि मे नेत्रजन्मनः अकालमृत्युहरणम् अपमृत्युनिवारणं शनिमन्त्रप्रभेदाये तैर्युक्तं यस्तवं शुभं प्रतिनाम चतुर्यन्तं नमोन्तं मनुनायुतं। श्रीशङ्कर उवाच नित्ये प्रियतमे गौरी सर्वलोकहिते रते गुह्याद्गुह्यतमं दिव्यं सर्वलोकोपकारकं शनिमृत्युञ्जयस्तोत्रं प्रवक्ष्यामि तवोऽधुना सर्वमङ्गलमाङ्गल्यं सर्वशत्रुविमर्दनं सर्वरोगप्रशमनं सर्वापद्विनिवारणं शरीरारोग्यकारणाम् आयुर्वृद्धिकरं नृणां यदि भक्तासि मे गौरी गोपनीयं प्रयत्नतः गोपितं सर्वतन्त्रेषु तच्छृणुष्व महेश्वरे ऋषिन्यासं करन्यासं देहन्यासं समाचरेत् मोहोग्रं मूर्धिं विन्यस्य मुखे वैवस्तवं न्यसेत् गले तु विन्यसेन्मन्दं बाह्मोर्महाग्रहं न्यसेत् यदि न्यसेन्महाकालं गुह्ये क्रीशतनुं न्यसेत् जान्वोतुण्डुचरं न्यास्त पादयोस्तु शनैश्चरम् एवं न्यासविधि कृत्वा पश्चात्कालात्मनः शने न्यासं ध्यानं प्रवक्ष्यामि तनोस्यार्वः पठेन्नरः कल्पादियुगभेदांश्च कराङ्गन्यासरूपिणः कालात्मनो न्यसेद्गात्रे मृत्युञ्जय नमोऽस्तु ते मन्वन्तराणि सर्वाणि महाकालस्वरूपिणः भावयेत् प्रतिप्रत्यङ्गे महाकालाय ते नमः भावयेत् प्रद्भवाद्याद्वान् शीर्षे कालजिते नमः। नमस्ते नित्यसेव्याय विन्यसेदयने भ्रुवोः शौर्ये च नमस्तेस्तु गाण्डयोर्विन्यसेद्रुतुन् श्रावणं भावयेद्दक्षिणोर्नमः कृष्णानिभाय च महोग्राय नमो भारदं तथा श्रवणयोर्न्यसेत् नमो वै दुर्निरीक्षाय चास्विनं विन्यसेन्मुखे नमो नीलमुखाय ग्रीवायां कार्तिकं न्यसेत् मार्गशीर्षं न्यसेद् ब्राह्मो महारौद्राय ते नमः ऊर्ध्वलोकनिवासाय पौषं तु हृदये न्यसेत् नमः कालप्रबोधाय माघं वैचोदरे न्यसेत् मन्दगाय नमो मेढ्रे न्यसेत् फाल्गुनं तथा पूर्वो न्यसे चैत्रमासं नमः शिवों भवाय च वैशाखं विन्यसेज्जार्वो नमः संवर्तकाय च जङ्घयोर्भावयेज्येष्ठं भैरवाय नमस्तथा आषाढं पाद्योश्चैव शनये च नमस्तथा कृष्णपक्षं च क्रूराय नमः आपादमस्तके न्यसेदाशीर्षपादान्ते शुक्लपक्षं ग्रहाय च नयसेन्मूलं पादयोश्च ग्रहाय शनये नमः। नमः सर्वजिते चैव तोयं सर्वाङ्गुलो न्यसेत् न्यसेद्गुल्फद्वये विश्वं नमः शुष्कतराय च विष्णुभं भावयेज्जङ्घो भयते शिष्टतमायते जानुद्येये घनिष्ठां च न्यसेत्कृष्णरुचे नमः। उरुद्वये वारुणां न्यसेत्कालभृते नमः। पूर्वभाद्रं न्यसेन्मेण्ड्रे जटाजूटधराय च पृष्ठ उत्तरभाद्रं च करालाय नमस्तथा रेवतीं च न्यसेन्नाभो नमो मन्दचराय च गर्भदेशे न्यसेदृस्त्रं नमः श्यामातराय च नमो भोगिस्त्रजे नित्यं यमं स्तनयुगे न्यसेत् न्यसत्कृत्तिकां हृदये नमस्तेलप्रियाय च रोहिणीं भावयेद्यस्ते नमस्ते खड्गधारिणे मृगं न्यसद्वामहस्ते। त्रिदण्डोल्लसिताय च दक्षोर्ध्वभावयेद्रौद्रं नमो वै बाणधारिणे। पुनर्वसुं मूर्धध्व नमो वै चापधारिणे। त्रिस्यं न्यसेदृक्षबाहो नमस्ते हरमन्यवे। सार्पं न्यसेद्वामबाहो चोग्रचापायते नमः। मद्यां विभावयेत्कण्ठे नमस्ते भस्मधारिणे। मुखे न्यसेद्भगर्क्षक् च नमः क्रूरग्रहाय च। भावयेदृक्षनासाया मर्यमाणस्वयोगिने। भावयेद्वामनासायां हस्तक्षं धारिणे नमः। त्वांश्रं न्यसेदृक्षकर्णे कृशकान्न प्रियायते। स्वातिं न्यसेद्वामकर्णे नमो ब्रह्ममयायते। विशाखं च दक्षनेत्रे नमस्ते ज्ञानदृश्यते। विश्वम्भे भावयेक्षीर्षे सन्ध्यौ कालायते नमः। प्रीतियोगं भ्रुवोर्सन्धो महामन्दः नमोऽस्तु ते। नेत्रयोः सन्धावायुस्म द्योगं भीष्मायते नमः। सौभाग्यं भावयेन्नासा सन्धो फलासनाय च। शोभनं भावयेत्कर्णे सन्धो पिण्यात्मने नमः। नमः कृष्णयातिगण्डं हनुसन्धो विभायते। नमो निर्मांसदेहाय सुकर्माणं शिरोधरे। घृतिं न्येसदृक्षबाहो पृष्ठे छायासुताय च। तन्मूलसन्धो शूलं च न्यसेद्रुग्रायते नमः। तत्कुर्परे न्यसेद्गण्डे नित्यानन्दायते नमः। वृद्धिं तन्मणिबन्धे च कालज्ञाय नमो न्यसेत्। ध्रुवं तङ्गुलिमूलसन्धो ध्रुवो तदङ्गुलिमूलसन्धो कृष्णायते नमः। व्याघातं भावयेद्वाम बाहुपृष्ठे कृशाय च। हर्षणं तन्मूलसन्धो भूतसन्तापिने नमः। तत्कुर्परे न्यसेद्वज्रं सानन्दाय नमोऽस्तु ते। सिद्धिं तन्मणिबन्धे च न्यसेत्कालाग्नये नमः। व्यातिपातं कराग्रेषु न्यसेत्कालकृते नमः। वरीयांसं दक्षपार्श्व सन्धो कालात्मने नमः। परिघं भावयेद्वाम पार्श्वसन्धो नमोऽस्तु ते। नसेदृक्षोरुसन्धो च शिवं वैकालसाक्षिणे। तज्जानो भावयेत्सिद्धिं महादेहायते नमः। साध्यं न्यसेच्च तद्गुल्फ सन्धो घोरायते नमः। न्यसेत्तदङ्गुलिसन्धो शुभं रौद्रायते नमः। न्यसेद्वामारुसन्धो च शुक्लकालविदे नमः। ब्रह्मयोगं च तज्जानो न्यसेत्सद्योगिने नमः। इन्द्रे तद्गुल्फसन्धो च योगाधीशायते नमः। न्यसेदङ्गुलिसन्धो नमो भव्याय वैधृतिं। चर्मणि भवकर्णं भावयेद्रज्वने नमः। बावलं भावयेद्रक्ते संहारक नमोऽस्तु ते। कौवलं भावयेद्रस्थिं नमस्ते सर्वभक्षिणे। तैतिलं भावयेन्मनसि आममांसप्रियायते। गरं न्यसेद्वपायां च सर्वग्रासायते नमः। नसेद्वर्जितं मज्जायां सर्वान्तक नमोऽस्तु ते। वीर्ये विभावयेद्दृष्टिं नमो मुन्यग्रतेजस। नमो मन्युग्रतेजस। रुद्रमित्रपितृवसु वारिण्येताञ्च पञ्चज। मुहूर्तांश्च दक्षपाद नखेषु भावयेन्नमः। खगेशाय च खस्थाय खेचराय स्वरूपिणे। पुरुहूतसत्मखे विश्ववेदो विधुंस्तथा। मुहूर्तांश्च वामपाद नखेषु भावयेन्नमः। त्यव्रताय सत्याय नित्यसत्याय ते नमः। सिद्धेश्वर नमस्तुभ्यं योगेश्वर नमोऽस्तु ते। वह्निनक्तं चरांश्चैव वरुणार्य नमो नकान्। मुहूर्तांश्च दक्षहस्त नखेषु भावयेन्नमः। लग्नोदयाय दीर्घाय मार्गिणे दक्षदृश्यते। वक्राय चात्रिक्रूराय नमस्ते वामदृश्यते नमस्ते वामदृश्यये वामहस्तनखेस्वन्त्य वर्णेशाय नमोऽस्तु ते। गिरिसाहिर्बुध्नपूषा जपस्द्रष्टांश्च भावयेत् राशिभोक्त्रे राशिगाय राशिभ्रमणकारिणे राशिनाथाय राशीनां फलदात्रे नमोऽस्तु ते। यमाग्निचन्द्रादितिज विधात्रीश्च विभावयेत् ऊर्ध्वहस्तदक्षिणेखस्वत्यकालाय ते नमः। तुलच्चस्थाय सौम्याय नक्रकुम्भगृहाय च समीरत्वष्टजीवांश्च विष्णुतिग्मदुतिन्यसेत् ऊर्ध्ववामहस्तनखे वन्यग्रहनिवारिणे तुष्टाय च वरिष्ठाय नमो राहुसखाय च। रविवारं ललाटे च न्यसेद्भीमादृशे नमः। सोमवारं न्यसेदास्ये नमो मृत्प्रियाय च। भौमवारं न्यसेत् स्वान्ते नमो ब्रह्मस्वरूपिणे। मेढ्रं न्यसेत् सौम्यवारं नमो जीवस्वरूपिणे। वृषणे गुरुवारं च नमो मन्त्रस्वरूपिणे। भृगुवारं मलद्वारे नमः प्रलयकारिणे। पादयोः शनिवारं च निर्मांसाय नमोऽस्तु ते। घटिका न्यसेत् केशेषु नमस्ते सूक्ष्मरूपिणे। कालरूपिन् नमस्तेस्तु सर्वपापप्रणाशकः। त्रिपुरस्य वधार्थाय शम्भुजाताय ते नमः। नमः कालशरीराय कालनुम्नाय ते नमः। कालहेतो नमस्तुभ्यं कालनन्दाय वै नमः। अखण्डदण्डमानाय त्वनान्दन्ताय वै नमः। कालदेवाय कालाय कालकालाय ते नमः। निमेषादिमहाकल्प कालरूपं च भैरवं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दातारं सर्वभव्यानां भक्तानां भयङ्करं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कर्तारं सर्वदुःखानां दुष्टानां भयवर्धनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। हर्तारं ग्रहजातानां फलानामघकारिणां मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। सर्वेषामेव भूतानां सुखदं शान्तमव्ययं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कारणं सुखदुःखानां भावाभावस्वरूपिणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। अकालमृत्युहरणम् अपमृत्युनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालरूपेण संसार भक्षयन्तं महाग्रहं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। दुर्निरीक्षं स्थूलरोमं भीषणं दीर्घलोचनं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। ग्रहाणां ग्रहभूतं च सर्वग्रहनिवारणं मृत्युञ्जयं महाकालं नमस्यामि शनैश्चरं। कालस्य वशगः सर्वे न कालः कस्यचिद्वशः तस्मात् त्वां कालपुरुषं प्रणतोऽस्मि शनैश्चरं। कालदेव जगत्सर्वं काल एव विलीयते कालरूपं स्वयं शम्भुः कालात्मा ग्रहदेवता। चन्द्रिशो रुद्रडाकिन्या क्रान्तश्चण्डी स उच्यते। विद्युदाकलितो नद्यां समारूढौ सराधिपः। चण्डीशः सुखसंयुक्तो जिह्वया ललितः पुनः। क्षतजस्तामसी शोभिः स्थिरात्मा विद्युतायुतुः। नमन्तो मनुरित्येषः शनितुष्टिकरः शिवे। आद्यन्तेष्टोत्तरशतं मनुमेनं जपेन्नरः। यः पठेत् शृणुयाद्वापि ध्यात्वा सम्पूज्य भक्तितः। त्रस्य मृत्युर्भयं नैव शतवर्षावधिप्रिये। ज्वरा सर्वे विनश्यन्ति दद्रुविस्फोटकच्छुकः। दिवा सौरिं स्मरेत् रात्रौ महाकालं यजन् पठेत्। जन्मर्षे च सदा सौरिर्जपेदेतत्सहस्रकम्। वेधगे वामवेधे वा जपेदर्धसहस्रकम्। द्वितीये द्वादशे मन्दे तनौ वा चाष्टमेऽपि वा। तत्र दासो भवेद्यावत् पठेत्तावदृणावधि। चतुर्थे दशमे वापि सप्तमे नवपञ्चमे गोचरे जन्मलग्नेशे दशास्वन्तर्दशासु च। गुरुलाघवज्ञानेन पठेदावृत्तिसङ्ख्यया। शतमेकं त्रयं वाथ शतयुग्मं कदाचन। आपदस्तस्य नश्यन्ति पापानि च जयं भवेत्। महाकालालये पीठे ह्यथवा जलसन्निधौ। पुण्यक्षेत्रे स्वत्वमूले तैलकुम्भाग्रतो गृहे। नियमेनैकभक्तेन ब्रह्मचर्येण मौनिना। श्रोतव्यं पठितव्यं च साधकानां सुखावहं। परं सत्ययनं पुण्यं स्तोत्रं मृत्युञ्जयाभिधं। कालक्रमेण कथितं न्यासक्रमसमन्वितं। प्रातःकाले शुचिर्भूत्वा पूजायां च निशामुखे। पठतां नैव दुष्टेभ्यो व्याघ्रसर्पादितो भयं। नाग्नितो न जलाद्वार्योर्देशे देशान्तरेऽथवा। न काले मरणं तेषां नापमृत्युभयं भवेत्। आयुर्वर्षतं साग्रं भवन्ति चिरजीविनः। नातः परतरं स्तोत्रं सनितुष्टिकरं महत्। शान्तिकं शीघ्रफलदं स्तोत्रमेतन्मयोदितं। तस्मात् सर्वप्रयत्नेन यदिच्छेदात्मनो हितं। कथनीयं महादेवी नैवा भक्तस्य कस्यचित्। इति मार्तण्डभैरवतन्त्रे महाकालशनिमृत्युञ्जयस्तोत्रं सम्पूर्णम्।